नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी अन्ताराष्ट्रतले भारतराष्ट्रं प्रधानशक्तिरूपेण प्रवर्धते इति ऑस्ट्रेलिया राष्ट्रस्य लोधि अधिष्ठानसङ्घः निरूपणं कृतवान् अस्ति। एशिया पसिफिक् मेखलायाः 20 राष्ट्राणां सैनिकवित्त नयतन्त्रविषयेषु कृतपरिशोधनायाम् एव ईदृश निर्णयः समजायत। तेषां पठने च अमेरिका चैना राष्ट्रयोः पश्चात् भारतराष्ट्रं तृतीयं स्थानम् अलभत। ऑपरेशन् सिन्दूर् परं भारतराष्ट्रं सैनिकदले निर्णायकशक्तिं प्रकटयन् वर्तते इति च ते अभिप्रयन्ति स्म। सैनिकशक्त्याः अभिवृद्धिरेव भारतराष्ट्रस्य स्थितिः उच्चस्थे आगन्तुं प्राप्ता अस्ति। अमेरिका राष्ट्रात् परं चैना राष्ट्रम् अभिभूय निक्षेपसौहृदराष्ट्रमिति सुनाम अपि भारतराष्ट्रम् अलभत। പഠനസൂചികായാം 80.4 ലബ്ധ്വാ അമേരിക്ക രാഷ്ട്രം തതഃ 73.7 ലബ്ധ്വാ ചൈനാരാഷ്ട്രം പശ്ചാത് 40 ലബ്ധ്വാ ഭാരതരാഷ്ട്രം ച തൃതീയ സ്ഥാനമലഞ്ചകാര। शिशुक्षेमसमितिः अस्मिन् वर्षे 80 संख्यां शिशून् दत्तारूपेण अदात्। अस्मिंश्च 10 शिशून् पितुः अथवा मातुः संरक्षणरूपे च दत्तवान्। भिन्नशेषियुक्तान् 22 शिशून् विदेशेषु दत्तवन्तश्च। केन्द्रसर्वकारस्य सेण्ट्रल् अडॉप्शन रिसोर्स मार्गेण एव दत्तकर्म समजायत। दत्तार्थं च CARA इति केन्द्रदत्तसङ्घे पञ्जीकरणं कर्तव्यं। पुरुषरक्षाकर्तुः कृते बालकं, स्त्रीरक्षाकर्तुः विषये बालिका-बालकभेदमन्ये च ददाति। अधुना शिशुक्षेमसमित्यां 86,100 शिशवः सन्ति। धन्यवादः।